कामेत प्रजापतिर्कामेतान् नादो नादो कामेत प्रजापतिर्कामेतान् नादा कामेतान् नादो नादो कामेतान् नादस्यागस्यामन् नादो कामेतान् नादस्याम् नादस्यागस्यामन् नादो नादस्यामिति स्यामन् नादो नादस्यामिति नादैत्यन्नादास्यामिति स्यागस्यामिति सहैति स्यागस्यामिति सः सहैति स एकमेकं सहैति स एकं स एकमेकं स एकं सप्तदशरात्रं सप्तदशरात्रमेकं स एकं सप्तदशरात्रम् एकं सप्तदशरात्रं सप्तदशरात्रमेकमेकं सप्तदशरात्रमवश्यत् सप्तदशरात्रमेकमेकं सप्तदशरात्रमवश्यत् सप्तदशरात्रमवश्यत् सप्तदशरात्रं सप्तदशरात्रमवश्यत् सप्तदशरात्रं सप्तदशरात्रमवश्यत् सप्तदशरात्रमिति सप्तदशरात्रम् अवश्यत्तमाहरतहरतातन्तमाहरतेन तेनाहरताहरतेन पंचा
Eva
तेनाद्यस्य परिगृहीत्ये परिगृहीत्या